शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरतवक्त्राद्याः पारिषद्याः परःशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे सुखदातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती श्रीनामभिद्यवतु। तैत्तरीय संहितान्तर्गत कृष्ण यजुर्वेद संहिता प्रथमकाण्ड प्रारम्भः। ओम श्रीगुरुभ्यो नमः। हरिः ओम्। गणानाम् त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदानः शृण्वन्नोतिभिः श्रीरसादनम्। ॐ महागणपतये नमः। ईशेर्वोर्जेत्वायवस्थोपायवस्थदेवो वत्सविता प्रार्थयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्नियादेव भागमूर्जस्वते पयस्वते प्रजापतिरणमीवायक्ष्मामावस्तेन नीशतमागसगुंसो रुद्रस्य हेतिः परिपूर्णत्वध्रुवा अस्मिन् गोपतौ स्यादभक्तेर्यजमानस्य पशून् पाहि। यज्ञस्य घोषदसि प्रत्युष्टकम् रक्ष प्रत्युष्टाराधय प्रेयमगाधिषणा बर्हिरक्ष मनुना कृता स्वधया विदष्टातावहन्ति कवयः पुरस्ताद्देवेभ्यो जुष्टमिह बर्हिरासते देवानाम् वर्षोतमसि वर्षवर्धमसि देवबर्हिर्मा त्वान्वङ्मातिर्यः पर्वतेनाध्यासमा क्षेत्रादेमारिषम् देवबलिः शतवर्षम् विवाह सहस्रवर्षाभिवयगम् मृहेम पृथिव्याः संवृजः पातिषु सम्भृता स्वासम्भराम् यदित्यैरास्नादीन्द्राण्ये सन्नहनम् मूढाचे ग्रन्थिम् रत्नावृषदेमास्थादिन्द्रस्य त्वा बाहुभ्यामुद्यक्षे बृहस्पतेर्मूर्ध्नाहरान्युर्वन्दरक्षमन्विहि गममधि सुन्धब्दम् दैव्याय कर्मणे देवयज्ञायै मादर्श्वनो धर्मो विद्यौरसि पृथिव्यसि विश्वधायासि परमेण नादृगम् हस्तमाक्वार्वसूनाम् पवित्रमधि शतधारम् वसूनाम् पवित्रमधि सहस्रधारकम् हुतस्तोमो हुता द्रप्सोऽग्नये बृहदेनाकाय स्वाहा द्यावा पृथिवीभ्यः पुंसा विश्वायुः सा विश्वव्यताः सा विश्वकर्मा सम्प्रच्छद्धमृतावरेरोर्मिणेर्मधुमत्तमानन्द्राधनस्य पातये सोमेन त्वादरतीन्द्राय तभिविष्णो हव्यगम् रक्षस्व। कर्मणेवाम् देवेभ्यः शकेयम् वेषाय त्वा प्रत्युष्टकम् रक्ष प्रत्युष्टानादयो धूरविधोर्वधोर्वन्तन्धोर्वदयोऽस्मान् धोर्वरितम् धोर्वयम् वयम् धोर्वामस्तम् देवान